एताभ्यश्च नमो नमः धरायै दिशे भूदेविकी याश्च देवता एतास्यं प्रतिवसन्ति एताभ्यश्च नमो नमः अवान्तरायै दिशे याश्च देवता एतास्यं प्रतिवसन्ति एताभ्यश्च नमो नमः ओम संध्यायै नमः सावित्रे नमः गायत्रे नमः सरस्वत्यै नमः मातृभ्यो नमः पितृभ्यो नमः आचार्येभ्यो नमः गुरुभ्यो नमः तं कामोरकार्षिन् मञ्जुरकार्षिन् नमो नमः अद दिग्देवता नमस्काराणि समर्पयामि दिग्देवता नमस्कार पर्यन्तं श्रीः जनक महाराज पुत्रीं साक्षात् लक्ष्मी स्वरूपो श्री जानकी सीता महालक्ष्मी महाराणी विधि कन्यजाः श्रीः दशरथ महाराज ज्येष्ठ सुपुत्रस्याः इक्ष्वाकुकुलतिलकस्याः सूर्यवंशोद्भवायाः श्रीः राजा रामचन्द्रो देवता इति वराजाः श्री मंगलसूत्रधारण मुहूर्तस्तु मुहूर्तो अस्तु నేను చెప్పినప్పుడు గట్టి మేళం వాయించండి, నేను స్టార్ట్ చేసుకోండి మేళాన్ని. మేళం స్టార్ట్ చేయండి.